భగవత్యై సరసిజనయనాయై నమో నమః. శుభోదయం. ఆనందాన్ని అందించేటువంటి శ్రీ శోభకృనామ సంవత్సరం ఉత్తరాయణం శిశిర ఋతువు ఫాల్గుణ మాసంలో శుక్లపక్షంతో కూడినటువంటి చతుర్దశి తిథిపూర్వకంగా సాగుతున్నటువంటి అందమైనటువంటి శనివారం నాడు అదిగో అందమైన విశాలమైనటువంటి కన్నులతో ప్రకాశవంతంగా ఉన్న మాతృవాత్సల్యమూర్తి పద్మావతీదేవి తమ యొక్క తిరుకళ్యాణ విశేషాన్ని తిరుకళ్యాణ మండపంలో నిర్వహించుకునేటువంటి మంగళకరమైనటువంటి క్షణాలు. సంసార క్లేశహంత్రీం స్మితరుచిరముఖీం సంసార క్లేశహంత్రీం స్మితరుచిరముఖీం అంటూ అదిగో అద్భుతమైనటువంటి రీతితో చిరునవ్వులు చిందిస్తున్నటువంటి అద్భుతమైన ముఖశోభతో సారశృంగార శోభాం సర్వైశ్వర్యప్రదాత్రీం సరసిజనయనాం సంస్థుతాం సాధుబృందైః సంసిద్ధస్నిగ్ధభావాం సురహితచరితాం సింధురాజాత్మభూతాం సేవే సంభావనీయానుపమితమహిమాం సచ్చిదానందరూపం. పావమానీర్యో అధ్యేతే ఋషిభిః సంభృతగం రసం తస్మై సరస్వతీ దుహే క్షీరగం సర్పిర్మధూదకం పావమానీ స్వస్త్యయనీః సుదుఘాహి పయస్వతీః ఋషిభిః సంభృతో రసః బ్రాహ్మణేష్వమృతగం హితం పావమానీర్దిశంతు నః ఇమం లోకమథో అముం కామాన్ సమర్థయంతు నః దేవీర్దేవైః సమాభృతాః పావమానీ స్వస్త్యయనీః సుదుఘాహి ఘృతశ్చుతః సంభృతో రసః బ్రాహ్మణేష్వమృతగం హితం येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मात् प्राजापत्यं पवित्रं शतोऽद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीते सह मा पुनातु सोमः स्वस्त्या वरुणः समीच्य यमो राजा प्रवर्णाभिः पुनातु मा जातवेदा भोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ओम शांति शांति शांति. प्रथमं मनस्तत्त्वाय सविता धियाः अग्नार्याचर्निचाय पृथिव्या अद्या भारत युक्तेन मनसा वयं देवस्य सवितुः सवे स्वर्गे याय शक्त्याः युक्त्वाय सविता देवान् स्वाहयतो धिया दिवम् बृहज्योतिः करिष्यतः प्रसुतः सविता प्रसोवादितान् युञ्जते मन उत युञ्जते धियो विप्रस्य बृहतो विपश्चिताः
विहोत्राः दधे वयुना विदेगयन्महे देवस्य सविदुः परिष्टुतिः वां ब्रह्मा पूर्व्यन्नमो भर्विश्लोकायतपथ्ये एव सूरेः शन्वन्दो विश्वे अमृतस्य पुत्रा आयेधामानि दिव्यानि तस्थुः यस्य प्रयाणमन्वन्ययद्ययोर्देवा देवस्य महिमानमोजसा यः पार्थिवानि विममे सयत सौरजाग्रसे देवः सवितामाहित्वना देवा सविता प्रसोभयज्ञं प्रसोभयज्ञपातिं भगाय निर्योगं धर्वः के तपोः के दन्नः पुनात् वाचस्पतिर्वाचं न स्पदतु इमन्नो देवसवितर्यज्ञं प्रणय देवो यज्ञ सखिविदग्न सत्राजितं धनजितज्ञ स्वार्जितम् ऋचास्तोमज्ञ समर्धय गायत्रेण रथं तरं बृहद्गायत्र वर्तने स्वाहा देवस्य त्वा सवितुः प्रासावेश्विनोः बाहुभ्याम् वोष्माहस्ताभ्याम् पृथिव्या सद आददे गायत्रेण छन्दसाङ्गिरस्मत्पृथिव्या सदस्थादग्निम्बोरेष्यमङ्गिरस्वदाभरा श्रेष्ठोभेन छन्दसाङ्गिरस्वत् अभ्रेरसि नार्यसि त्वया वयमग्निज्ञसाघमखणेतुम् सधस्थ आजागतेन छन्दसाङ्गिरस्वत् हस्ता आदाय सविता बिभ्रदभ्रज्ञहिरण्यये अग्निर्ज्योतिर्निचाय पृथिव्या अध्याभारदानुष्टुभेन छन्दसाङ्गिरस्वत् प्रथोहर्तं वाजिन्नार्द्रावरिष्ठमनोसम्बतम् दिवि ते जन्म परममन्तरिक्षे तवनाभिपृथिव्यामधियो निरिते इञ्जाधाज्ञरासाभं युवमस्मिन् यामे वृषन्वसो अग्निं भरं दमस्मयुम् योगे योगे तवस्तारं वाजे वाजे हवामहे सखाय इन्द्रमूतये प्रतोर्वन्नेह्यवक्रामन्नसस्ते रुद्रस्य गानपत्यं मयो भूरेः पूर्वन्तरिक्षं वेः स्वस्ति गव्योतिरभयानि कृण्वन् पोष्णासयुजा सह पृथिव्या सदस्थादग्निम्बोरेष्यमङ्गिरस्वदाभरा अग्निम्बोरेष्यमङ्गिरस्वदच्छेमोऽग्निम्बोरेष्यमङ्गिरस्वद्भारिष्यामः अन्वग्निरुषसामग्रामख्यदन्वहानि प्रथमो जातवेदाः अनसूर्यस्य पुरुत्रा च रश्मेन नुद्यामाः पृथिवे आततन्था आगत्य वाद्यध्वा नग्न सर्वामृधो विदो नुते अग्न्यज्ञ सधस्थे महति चक्षुषा निचेकेशते आक्रम्य वाजन् पृथिवीमग्निमिच्छरुचा त्वं भूमे ऋत्वाय नो ब्रूहि यदक्षणे मतं वयम् योस्ते पृष्ठं पृथिवी सधस्थमा
मान्तरिक्षज्ञसमुद्रो योनेः विख्याय चक्षुषा त्वमभितिष्ठप्रतन्यतः उत्क्राममहते सौभागायास्मादास्थानाद्रविणोद वाजिन् वयज्ञस्यामसुमतौ पृथिव्या अग्निखनन्त उपस्थे अस्याः उदक्रमे द्रविणोदावाज्यर्वाकशुलोकज्ञशुक्रतं पृथिव्याम् ततः खनेमसुप्रदेगमग्निज्ञस्वरुहान अधिनाकमुत्तमम् आत्वा जघर्मि मनसा घृतेन प्रतीक्षयन्तं भुवनानि विश्वा पृथन्ते पश्चावयसा बृहन्तं व्यचेष्ठमन्ये प्रभसन्दृशानम् विश्वतः प्रत्यञ्जन्यघर्म्य रक्षसा मनसा तज्जोषत मर्यस्रे स्पृहयत्वर्ण अग्निर्नाभिमृशे तन्वा गर्भोराणः परिवाजापदः कविरग्निर्हव्यान्यक्रमेत् दधद्रत्नानि दासुषे परित्वाग्नेपुरं वयं व्यप्रज्ञसहस्य धीमहे दृशत्वार्णं दिवे दिवे भेत्तारं भङ्गुरावताम् त्वमग्नेद्युभिस्त्वमासु सूक्ष्मनिस्त्वमद्भ्यस्त्वमश्मनस्परे त्वं वनेभ्यस्त्वमोषधेभ्यस्त्वं नृणां नृपत् जायसे शुचिः देवस्य त्वा सवितुः प्रासावेश्विनोर् बाहुभ्यां पूष्णाहस्ताभ्याम् पृथिव्या सदस्थादग्निम्बोरेह्य मङ्गिरस्मत्खानामि ज्योतिष्मन्दं वाग्ने सुप्रदेगमजस्रेण भानुना देद्यतम् शिवं प्रजाभ्यो हिग्सन्तं पृथिव्या सदस्थादग्निम्बोरेह्य मङ्गिरस्मत्खानामः अपां पृष्ठमासि योनिरग्नः समुद्रमभितः पिन्वामानं वर्धमानो महा आच पुष्कर दिवो मात्रायावरिम्ना प्राथस्व शर्मा च स्थो वर्मा च स्थो छिद्र बहुले उभे व्यचस्वते संवासाधामृतमग्निम्बोरेह्यम् संवासाधाज्ञस्वर्विदा समेचे उरासात्मना अग्निमन्तर्बारिष्यन्ते ज्योतिष्मन्दमजस्रमित् पुरेष्यास विश्वभरा अथर्वा त्वा प्रथमो निरामन्थदग्ने त्वामग्ने पुष्करादद्यथर्वा निरामन्थताम् मूर्ध्वा विश्वस्य वाघ्रताः तमत्वादध्यङ्ग्रह पुत्र एध अथर्वणः वृत्राहनं पुरन्दरम् तमत्वापाध्यो वृषा समेदस्योहन्तमम् धनञ्जयगरणे रणे सेदाहोतश्वो लोके चेकित्वान् साधया यज्ञसोकृतस्य योनो देवावेद्देवान् हविषायजास्यग्ने बृहद्यजमाने वयो दोः
निहोता होतृषदनें विधानस्त्वेषो दे दिवां आसदत्सु दक्षाः अदब्धव्रतप्रमदर्वसिष्ठः सहस्रम्भर शुचे जिह्वो अग्निः सग्नसेदस्व महा अस्य शोचस्व देववेतामः धूममग्न अरुषं मे येभ्यसृज प्रशस्तदर्शतम् अपो देवेरुपसृज मधुमतेरयक्ष्माय प्रजाभ्यः आसामास्तानादुज्जेहतामोषदय स्वपिप्पलाः सन्देवायुर्मातरिष्मा दधातोत्थानाय हृदयं यद्विकस्तम् यो देवानाञ्चरसि प्राणथेन कस्मै देववशालस्तु तुभ्यम् सुजातो ज्योतिषा सह शर्म परोधमास दत्स्वाहा आसो अग्न विश्वरोपज्ञ संव्यायस्व विभावसो उदोतिष्ठस्वद्भराभानो देव्याधिया दृशे च भासा बृहतासो शुक्पनिराग्ने याहिषु शस्तिभिः ऊर्ध्व ऊषुण ऊतये तिष्ठा देवो न साधिता ऊर्ध्ववाजस्य समेताय दञ्जभर्मागद्धर्विह्वया महे स जातो गर्भो असिरोदस्योरग्ने चारुर्विभृत ओषधीषु क्षेत्रस्य परितमाग्रस्य त्वं प्रमातृभ्यो अधिकनिक्रदद्योः स्थिरो भवभेद्वङ्ग आशुर्भवभाज्यर्पन् पृथुर्भवसुषदस्त्वमग्नेः पुरेशवाहनः शिवो भव प्रजाभ्यो मानुषेभ्यस्तमङ्गिरः मात्या वा पृथिवे अभिशोचेर्मोऽन्तरिक्षं मा वनस्पतीन् प्रैतो वाचे कनक्रदुन्नाना दद्रासा भस्पत्वा भरन्नग्निं वोरेष्यं मापाद्यायुषः पुरा वृषाग्निं वृषानं भरन्नपाङ्गर्भग् समुद्रियम् अग्न आयाहि वीतये ऋतज्ञ सत्यमग्निं वोरेष्य मङ्गिरस्मद्भारामः ओषधय प्रते मोदध्वमग्निमेतज्ञ शिवमायन्तमभ्यत्रायुष्माः व्यश्यन् विश्वा अनिरा अमे वानिषेदन् अपादुर्मतिञ्जहे ओषधय प्रते गृह्णेत पुष्पावदे प्रसोपरेः ओषधे प्रते गृह्णेत पुष्पावदे स्वपिप्पलाः अयं वो गर्भऋत्वयः रत्नज्ञ सधस्थमास दते विपाजसा पृथुनाशोषो च नो बाधस्मद्विषो रक्षसो अमेवोः सुशर्माणो बृहतः शर्माणश्चामग्नरहग सुहवस्य प्रणेतौ आपोहिष्ठामयो भुवस्तान ऊर्जेदधातना महेरणाय चक्षसे यो वशिवतमोरसस्तस्य भाजयते हणाः कुशतेरेव मातराः
तस्मा अरङ्गमामभो यस्य क्षयाय जिन्वथा आपो जनयाथा जनः मित्रसज्ञसृज्या पृथिवीं भूमिं ज्योतिषासः जातवेदसमयक्ष्मायत्वा सज्ञसृजामि प्रजाभ्यः रुद्रासज्ञसृज्या पृथिवीं बृहज्योतिस्समेधिरे येषां भानुरजस्रयुच्छुक्रो देवेषु रोचते सज्ञसृष्टां वसुभिरुद्रेभिरे कर्मण्यां मृदम् हस्ताभ्यां मृद्वें कृत्वा सेने बाले कृणोतु ताम् सेने बाले शोकपर्दाशो कुरेरासौपसा सातुभ्यामदिते मह्योखां दधातु हस्तायोः उखां कृणोतु शक्त्या बाहुभ्यामदितिर्धिया माता पुत्रं यथोपस्थे साग्निं बिभर्तु गर्भा मखस्य शिरोऽसि वसा वस्त्वा कृण्वन्तु गायत्रेण छन्दसाङ्गिरस्वध्रुवासि पृथिव्यासि धारयामय प्रजाग्राय स्पोषं गौपत्यज्ञ सुवीर्यज्ञ सजातान्यजमानाय रुद्रास्त्वा कृण्वन्तु ध्रुवास्यन्तरिक्षमसि धारयामय प्रजाग्राय स्पोषं गौपत्यज्ञ सुवीर्यज्ञ सजातान्यजमानाय आदित्यास्त्वा कृण्वन्तु जागतेन छन्दसाङ्गिरस्वध्रुवासि द्यौरसि धारयामय प्रजाग्राय स्पोषं गौपत्यज्ञ सुवीर्यज्ञ सजातान्यजमानाय विश्वे त्वा देवा वैश्वानराः कृण्वन्त्वानुष्ठुभेन छन्दसाङ्गिरस्वध्रुवासि दिशोऽसि धारयामय प्रजाग्राय स्पोषं गौपत्यज्ञ सुवीर्यज्ञ सजातान्यजमानाय आदित्यैरास्नास्य दिदिष्टे बिलं गृभ्रातो कृत्वा यसामहे मुखां मृण्मये योनिमग्नये पुत्रेभ्यः प्रायच्छददिति श्रपयानिति वसा वस्त्वा धूपयन्तु गायत्रेण छन्दसाङ्गिरस्वद्रुद्रास्त्वा धूपयन्तु त्रेष्टोभेन छन्दसाङ्गिरस्वत् आदित्यास्त्वा धूपयन्तु जागतेन छन्दसाङ्गिरस्वत् विश्वे त्वा देवा वैश्वानराधोपयन्त्वानुष्टुभेन छन्दसाङ्गिरस्वत् इन्द्रस्त्वाधोपयतु वरुणस्त्वाधोपयतु विष्णुस्त्वाधोपयतु आदिदेष्टा देवी विश्वदेव्यावती पृथिव्या सदस्थे अङ्गिरस्वत्खानत्ववटा देवानां त्वा पत्नेर्देवेर्विश्वदेव्यावती पृथिव्या सदस्थे अङ्गिरस्वद्दधतोऽखे धिषणास्त्वा देवेर्विश्वदेव्यावती
पृथिव्या सदस्थे अंगिरस्वदभिन्दधामुखे वरोत्रेष्ट्वा देवेर्विश्वदेव्यावतीः पृथिव्या सदस्थे अंगिरस्वच्छ्रापयन्तोऽघे विनास्त्वा देवेर्विश्वदेव्यावतीः पृथिव्या सदस्थे अंगिरस्वत्पाचन्तोऽघे जनायस्त्वाच्छिन्नपत्रा देवेर्विश्वदेव्यावतीः पृथिव्या सदस्थे अंगिरस्वत्पाचन्तोऽघे मित्रस्य जर्गणे धृतो वो देवस्य सानसे द्युम्नं चित्रश्रावस्तमम् देवस्त्वा सवितोत्तापतु सोपाने स्वं गुरे स्वबाहु ऋतशक्त्या अव्यथमाना पृथिव्यामाशा दिशा प्रणा उत्थाय बृहते भवोदोदष्ठध्रुवात्वम् मित्रैतान्त उखां परे दधाम्यभित्या येषामाभेदि वसावस्त्वाच्छन्दं त्वगायत्र नच्छन्दसाङ्गिरस्व रुद्रास्त्वाच्छन्दं त्रयेष्टोभेनच्छन्दसाङ्गिरस्वत् आदित्यास्त्वाच्छन्दन्तु जागतेन छन्दसाङ्गिरस्वत् विश्वे त्वा देवा वैश्वा नरा आच्छन्दन्त्वानुष्टुभेनच्छन्दसाङ्गिरस्वत् आगोदिमग्निं प्रयुजज्ञ स्वाहा मनो मेदामग्निं प्रयुजज्ञ स्वाहा चित्तं विज्ञातमग्निं प्रयुजज्ञ स्वाहा मनो स्वाहा प्रजापतये मनवे स्वाहाग्नये वैश्वानराय स्वाहा विश्वो देवस्य नेतुर्मर्को वरेदसख्यं विश्वो राययेषु द्युम्नम्रणेत पुष्यसे स्वाहा मासु बिद्धा मासु ऋषोऽम्बाधृष्णुवेरयस्वसो अग्नश्चेदङ्कारिष्यथः दृग्गाः स्वदेवे पृथिवी स्वस्तया आसुरे माया स्वधया कृतासि जुष्टं देवेभ्य इदमस्तु हव्यमनिष्टा त्वमुदेहि यज्ञ अस्मिन् विरासुद प्रत्नः तावरेण्यः सहसस्पुत्रो अद्भुतः परस्य अधि सम्पतो पार्वा अभ्यातारा यत्राहमस्मिता आवा परमस्या परामतो रोहिदश्व इहागहि पुरेष्य पुरप्रियोऽग्ने त्वन्तारामृधाः यदग्ने कानि कानि चिदाते दारो निदध्मसि सर्वं तदस्त्वते घृतं तज्जोषस्वयवेष्ट्या यदत्योपजिह्वे कायत्वम्रादि सर्पदे सर्वं तदस्त्वते घृतं तज्जोषस्वयवेष्ट्या आहारहरप्रायावं भरन्तोष्वाय वतिष्ठत् घोषमस्मै वायस्पोषेण समिषामदन्तोऽग्ने माते प्रदेवे सारिषामाम्
नाभा पृथिव्या सामेधान अग्नौ रायस्पोषाय बृहते हवामहे यरं मदं बृहदग्धं यजत्रं चेतारमग्निं पृतानासु सासगिम् यास्येना अभेत्वारेराव्याधिने रुगाना उत येस्तेनाय च तस्कारास्ताग्रस्ते अग्नेऽपि दधाम्यास्ये दग्गष्ट्राभ्याम् अलिं लोञ्जम्भेस्तस्कारा उत हनभ्याग्रस्तेनां भगवस्ताग्रस्तङ्खाद सुखादितान् ये जनेषु मलिं लवस्तेनासस्तस्कारावने ये कक्षेष्वगायवस्ताग्नस्ते दधामि जम्भायोः यो अस्मभ्यमराधीयाद्यश्चानान्वेषादे जनाः निन्दाद्यो अस्माभिप्साच्च सर्वं तम् अस्मसाकुरु सग्गसेदं मे ब्रह्म सग्गसेदं वीर्यं बलम् सग्गसेदं क्षत्रं जिष्णुयस्याहमस्मि पुरोहितः उदेशां बाहो आतिरमुत्पच्चो अथो बलम् क्षिणोमि ब्रह्माणामित्रानुन्नायामि स्वा अहम् अन्नापतेर्नस्य नो देह्यनमेवस्य सुष्मिनः प्रप्रादातारं दारिष ऊर्जन्नो देहि द्विपदे चतुष्पदे विश्वकर्मणे स्वाहा पुनस्त्वादित्या रुद्रावसावसमिं दधां पुनर्ब्रह्माणो वसुनेध यज्ञैः घृतेन त्वं तन्वं वर्धयस्व सत्याः सन्तो यजमानस्य कामा स्वाहा आज्ञा वैष्णवमित्य आज्ञा वैष्णवम् एकादशकपालमित्येकादशकपालं नृति वपेत् अभिचरन्नित्यभिचरन् सरस्वती आज्यभागे त्याज्यभाग स्यात् बार्हस्पत्यः चरुः यत् आज्ञा वैष्णव इत्या आज्ञा वैष्णवः एकादशकपाल इत्येकादशकपालः भवति अग्निः सर्वा आह देवता आह विष्णुः यज्ञः देवताभिः च एव एनं यज्ञेन च अभीति चरति सरस्वती आज्यभागे त्याज्यभाग भवति वाक् वै सरस्वती वाचा एव एनं अभीति चरति बार्हस्पत्यः चरुः भवति ब्रह्मा वै देवानां बृहस्पतिः ब्रह्मणा एव एनं अभीति चरति प्रतीति वै परस्तात् अभिचरन्तमित्यभिचरन्तम् अभीति चरन्ति द्वे द्वे इति द्वे द्वे पुरोनुवाक्ये इति पुरः अनुवाक्ये कुर्यात् अतीति प्रयुक्त्या इति प्रयुक्त्यै एतया एव यजेत अभिचर्यमाण इत्यभिचर्यमाणः देवताभिः एव देवता आह प्रतिचरतीति प्रतिचरति यज्ञेन यज्ञं वाचा वाचं ब्रह्मणा ब्रह्मा सह देवता आह च एव यज्ञं च मध्यतः व्यवसर्पतीति वि अवसर्पति तस्या न कुतः च न उपाव्याध इत्युपाव्याधः भवति न एनम् अभिचरन्नित्यभिचरन् स्तृणुते आज्ञा वैष्णवमित्या आज्ञा वैष्णवम् एकादशकपालमित्येकादशकपालं निरिति वपेत् यं यज्ञः न उपनमेदित्युपानमेत् अग्निः सर्वा आह देवता आह विष्णुः यज्ञः अग्निं च एव विष्णुं च स्वेन भागधेयेनेति भागधेयेन
उपेति धावति तौ एव अस्मै यज्ञं प्रेति यच्छतः उपेति एनं यज्ञः नमति आज्ञा वैष्णवमित्या आज्ञा वैष्णवं घृते चरुं निरति वपेत् चक्षुष्काम इति चक्षुः कामः अग्नेः वै चक्षुषा मनुष्याः वीति पश्यन्ति यज्ञस्य देवाः अग्निं च एव विष्णुं च स्वेन भागधेयेनेति भागधेयेन उपेति धावति तौ एव अस्मिन् चक्षुः दत्तः चक्षुष्मान् एव भवति धेन् वै वै एतत् रेतः यत् आज्यम् अनडुहः तण्डुलाः मिथुनात् एव अस्मै चक्षुः प्रेति जनयति घृते भवति तेजः वै घृतं तेजः चक्षुः तेजसा एव अस्मै तेजः चक्षुः अवेति रुन्धे इन्द्रियं वै वीर्यं वृङ्क्ते भ्रातृव्यः यजमानः अयजमानस्य अध्वरकल्पामित्यध्वरा कल्पां प्रतिनिरिति वपेत् भ्रातृव्ये यजमाने न अस्य इन्द्रियं वीर्यं वृङ्क्ते पुरा वाचः प्रवदितोरिति प्रवदितोः निरिति वपेत् यावती एव वाक् ताम् अप्रोदितामित्यप्र उदितां भ्रातृव्यस्य वृङ्क्ते एताम् अस्य वाचं प्रवदन्तीमिति प्रवदन्तीम् अन्याः वाचः अनुप्रेति वदन्ति ताः इन्द्रियं वीर्यं यजमाने दधति आज्ञा वैष्णवमित्या आज्ञा वैष्णवम् अष्टाकपालमित्यष्टाकपालं निरति वपेत् प्रातः सवनस्येति प्रातः सवनस्य आकाल इत्या आकाले सरस्वती आज्यभागे त्याज्य भागा स्यात् बार्हस्पत्यः चरुः यत् अष्टाकपाल इत्यष्टाकपालः भवति अष्टाक्षरेत्यष्टा अक्षरा गायत्री गायत्रं प्रातः सवनमिति प्रातः सवनं प्रातः सवनमिति प्रातः सवनम् एव तेन आप्नोति आज्ञा वैष्णवमित्या आज्ञा वैष्णवम् एकादशकपालमित्येकादशकपालं निरति वपेत् माध्यन्दिनस्य सवनस्य आकाल इत्या आकाले सरस्वती आज्यभागे त्याज्य भागा स्यात् बार्हस्पत्यः चरुः यत् एकादशकपाल इत्येकादशकपालः भवति एकादशाक्षरेत्येकादश अक्षरा त्रिष्टुप् त्रैष्टुभं माध्यन्दिनं सवनं माध्यन्दिनम् एव सवनं तेन आप्नोति आज्ञा वैष्णवमित्या आज्ञा वैष्णवम् द्वादशकपालमिति द्वादशकपालं निरति वपेत् तृतीय सवनस्येति तृतीय सवनस्य आकाल इत्या आकाले सरस्वती आज्यभागे त्याज्य भागा स्यात् बार्हस्पत्यः चरुः यत् द्वादशकपाल इति द्वादशकपालः भवति द्वादशाक्षरेति द्वादश अक्षरा जगति जागतं तृतीय सवनमिति तृतीय सवनं तृतीय सवनमिति तृतीय सवनम् एव तेन आप्नोति देवताभिः एव देवताः प्रतिचरतीति प्रतिचरति यज्ञेन यज्ञं वाचा वाचं ब्रह्मणा ब्रह्मा कपालैः एव छन्दागुंसि आप्नोति पुरोडाशैः सवनानि मैत्रा वरुणमिति मैत्रा वरुणम् एककपालमित्येककपालं निरति वपेत् वशायै काले या एव असौ भ्रातृव्यस्य वशा अनुबन्ध्येत्यनुबन्ध्या सो इति एव एषा एतस्य एककपाल इत्येककपालः भवति न हि कपालैः पशुम् अर्हति आप्तुम् असौ आदित्यः नावीति अरोचता तस्मै देवाः प्रायश्चित्तिम् ऐच्छन् तस्मै एतं सोमा रौद्रमिति सोमा रौद्रं चरुं निरिति अवपन् तेन एव अस्मिन् रुचम् अदधुः यः ब्रह्मवर्चस काम इति ब्रह्मवर्चसा कामः स्यात् तस्मै एतं सोमा रौद्रमिति सोमा रौद्रं चरुं निरिति वपेत् सोमं च एव रुद्रं च
स्वेन भागधेयेनेति भागधेयेन उपेति धावति तौ एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसं धत्तः ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति तिष्या पूर्णमास इति तिष्या पूर्णमासे निरिति वपेत् रुद्रः वै तिष्यः सोमः पूर्णमास इति पूर्णमासः साक्षादिति साक्षात् एव ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवेति रुन्धे परिश्रित इति परिश्रिते याजयति ब्रह्मवर्चसस्येति ब्रह्मवर्चसस्य परिगृहीत्या इति परिगृहीत्यै श्वेतायै श्वेतवत्साया इति श्वेतवत्सायै दुग्धं मथितम् आज्यं भवति आज्यं प्रोक्षणमिति प्रोक्षणम् आज्येन वार्जयन्ते यावत् एव ब्रह्मवर्चसमिति ब्रह्मवर्चसं तत् सर्वं करोति अतीति ब्रह्मवर्चसमिति ब्रह्मवर्चसं क्रियते इति ఓం నమో భగవత్యై కళ్యాణసుందర్యై నమో నమః. చక్కని మంత్రమూర్తి, మాతృవాత్సల్యమూర్తి అయినటువంటి అమ్మ పద్మావతీదేవి తమ యొక్క నిత్య కళ్యాణోత్సవ విశేషంలో భాగంగా అదిగో సమస్తమైన సౌందర్య సంపదలతో ఒకవైపు స్వర్ణ సింహాసనం మీద అద్భుతమైనటువంటి కరచరణాది అవయవ విశేషాలతో ప్రత్యక్షమై అన్ని విధాలైనటువంటి ఉపచార విశేషాలను పాంచరాత్ర ఆగమ విధానంతో స్వీకరిస్తూ అమ్మ అదిగో పుష్ప కిరీటాన్ని ధరించి శ్రేష్టమైన పరిమళభరితమైనటువంటి అనేక పుష్పాలు హారాలుగా మారి అమ్మవారిని సేవిస్తూ ఉండగా చిరునవ్వులు చిందిస్తూ చక్కని పెండ్లి కూతురు అద్భుతమైన ఆధ్యాత్మిక శక్తి సంపదలతో సాక్షాత్తు పరమాత్మలో భాగం, పరమాత్మకు అనన్యం, పరమాత్మ కంటే భిన్నం కాని ఆయనలో ఉన్నటువంటి శక్తి రూపమే అందమైన చిరునవ్వులు చిందించేటువంటి మంత్రముగ్ధగా, మంత్రనాయికగా, సమస్తమైనటువంటి శృంగార శోభలతో సమస్తమైన ఐశ్వర్యాలను ఇవ్వడానికి సన్నద్ధమై విశాలమైనటువంటి కన్నులతో సగుణ సాకార రూపంలో సాధు బృందాలు మహాత్ములందరి చేత కూడా కీర్తించబడుతూ అదిగో అమ్మా సింధురాజాత్మభూతాం సముద్ర రాసకుమార్తెగా అవతరించినటువంటి దివ్యమూర్తివి, సాక్షాత్తు పరమాత్మ యొక్క లక్షణాలతో కూడినటువంటి సచ్చిదానందం. పరమాత్మ ఇంద్రియాలకు కనబడడు, గోచరం కాడు. అటువంటి స్వామిని, అటువంటి పరమాత్మని ఎలా కనుక్కోవడం అంటే ఆయనకు లక్షణం చెబుతుంది శాస్త్రం. సచ్చిదానందో బ్రహ్మ, సత్ అనేటువంటిది ఒక లక్షణం, చిత్ అనేటువంటిది ఒక లక్షణం, ఆనందం అనేది ఒక లక్షణం. ఈ మూడు లక్షణాలతోనే పరమాత్మను గుర్తుపట్టాలి అని. పరమాత్మ తప్ప మరి ఇంకా ఏమీ లేదు. ఇక్కడ విశ్వరూపంగా కనబడుతున్నది ఆయనే. బంగారమే అనేక రూపాలతో కనబడినట్లుగా పరమాత్మనే నిరాకారుడైనటువంటి పరమాత్మ సాకారమైనటువంటి విశ్వరూపంగా మనం పూజించేటువంటి దేవతా రూపాలుగా కూడా కనబడుతున్నది ఆయనే. అయితే ఈ రూపాలన్నీ కూడా అదృశ్యమైపోతాయి. ఆ పరమాత్మ మాత్రం ఎప్పుడూ మిగిలి ఉంటాడు. అనేక రకాల డిజైన్లలో తయారు కావచ్చు ఆభరణాలు, కానీ అవన్నీ శాశ్వతం కాదు. కరిగిస్తే కరిగిపోతాయి, కరిగి ఏమైపోతాయి? మళ్ళీ బంగారుగా మారుతుంది. అలాగే పరమాత్మ యొక్క శక్తి రూపం రూపుగట్టి విశ్వంగా మారుతుంది. మళ్ళీ విశ్వం పరమాత్మగానే సత్యం. అదిగో అటువంటి ఆ తల్లి అదిగో సగుణ రూపంలో చక్కగా మాంగళ్యధారణ స్వీకరిస్తున్నారు. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. కల్పమానముపక్లుప్తం క్లుప్తం శ్రేయోవసీయ ఆయత్సంభోతం చిత్రకేతుః ప్రభాన్ సంభాన్ జ్యోతిష్మాగస్తేజస్వానాతమగ్యస్తపన్నభితపన్న రోచతో రోచమాన శోభన శోభమాన కళ్యాణ.
చదువరో తక్కక జేగట వేసి ऐन्द्रम् एकादशकपालमित्येकादश कपालम् निरतिमपेत् मारुतम् सप्तकपालमिति सप्तकपालम् ग्रामकाम इति ग्रामकामः इन्द्रम् च एव मरुतः च स्वेन भागधेयेनेति भागधेयेन उपेति धावति ते एव अस्मै सजातानिति स जातान् प्रेति यच्छन्ति ग्रामी एव भवति आहवनीय इत्य आहवनीये ऐन्द्रम् अधीति श्रयति गार्हपत्य इति गार्हपत्ये मारुतम् पापवस्य सस्येति पापवस्य सस्य विधृत्य इति विधृत्यै सप्तकपाल इति सप्तकपालः मारुतः भवति सप्तगणा इति सप्तगणाः वै मरुतः गणश इति गणाशः एव अस्मै सजातानिति स जातान् अवेति रुन्धे अनुच्यमान इत्यनु उच्यमाने एति साधयति विषम् एव अस्मै अनुवर्त्मानमित्यनुवर्त्मानं करोति एताम् एव निरतिमपेत् यः कामयेत क्षत्राय च विषे च समदमिति समदम् दध्याम् इति ऐन्द्रस्य अवद्यन्नित्यवाद्यन् ब्रूयात् इन्द्राय अन्विति ब्रूहि इति आश्राव्येत्य आश्राव्य ब्रूयात् मरुतः यजा इति मारुतस्य अवद्यन्नित्यवाद्यन् ब्रूयात् मरुद्भ्य इति मरुद्भ्यः अन्विति ब्रूहि इति आश्राव्येत्य आश्राव्य ब्रूयात् इन्द्रम् यजा इति स्वे एव एभ्यः भागधेय इति भागाधेये समदमिति समदम् दधाति पितृगम्हाणा इति पितृगम्हाणाः तिष्ठन्ति एताम् एव निरतिमपेत् यः कामयेत कल्पेरन् इति यथा देवतमिति यथा देवतम् अवदायेत्यवादाय यथा देवतमिति यथा देवतम् यजेत् भागधेयेनेति भागाधेयेन एव एनान् यथा यथमिति यथा यथम् कल्पयति कल्पन्ते एव ऐन्द्रम्
ఏకాదశ కపాలమిత్యేకాదశ కపాలం నిరుతిమపేత్ వైశ్వదేవమితి వైశ్వదేవం ద్వాదశ కపాలమితి ద్వాదశ కపాలం గ్రామకామ ఇతి గ్రామకామః ఇంద్రం చ ఏవ యో దీక్షామతిరేచయతి సప్తాహం ప్రచరంతి సప్తవైశీర్షణ్యాః ప్రాణాః ప్రాణాదీక్షాత్ ప్రాణైరేవ ప్రాణాదీక్షామవరుంధే పూర్ణాహుతిముత్తమాంజుహోతి సర్వం వై పూర్ణాహుతిః సర్వమేవాప్నోతి అథో ఇయం వై పూర్ణాహుతిః అస్యామేవ ప్రతిష్ఠతి ఓం నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణుః ప్రచోదయాత్ స్వాహా ఓం మహాదేవ్యై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో లక్ష్మీః ప్రచోదయాత్ స్వాహా